श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीरामानुजाष्टकम्। रामानुजाय मुनये नमः। मुक्तिमात्रं कामातुरोऽपि कुमतिः कलयन्नभीष्टं यामामनन्ति यमिनां भगवज्जनानां तामेव विन्दति गतिं तमसः परस्तात् सोमावचूड सुरशेखरदुष्करेण कामातिदोऽपि तपसा चपयन्नदानि रामानुजाय मुनये नम इत्युक्त्वा को वा मही सहचरे कुरुतेऽनुरागं रामानुजाय नम सकृद्गणीते यो मानमत्सरमदस्मर दूषितोऽपि प्रेमातुरः प्रियत मामपहाय पद्मां भूमा भुजंग शयनस्तमनुप्रयाति वामालकाशयन वागुरि कागृहीतं क्षेमाय किञ्चिदपि कर्तु मनीह मानं रामानुजो यतिपतिर्यदि नेक्षते मामाकोऽयमिति मुच्यति माधवोऽपि रामानुजेति यदिदं विदितं जगत्यां नापापि न श्रुति समीपमुपैति येषां मामामदीय इति विरूपेक्षितास्ते रामानुविद्वमनसो निपतन्त्यदोदः नामानुकीर्त्य नरकार्तिहरं यदीयं व्योमादिरोहति पदं सतलोऽपि लोकः रामानुजो यतिपतिर्यदि नाविरासीत् को यादृशः प्रभविता भवमुत्तरीतुं सीमा महीन्द्रपदवीं पृथ्वीमवाप्तुं वैमानिकेश्वरपुरीमधिवासितुं वा व्योमादिरोढुमपि न स्पृहयन्ति नित्यं रामानुजाङ्घ्रियुगशं शरणं प्रपन्नाः मामादुनोति मनसोऽपि न गोचरं यत् भूमा सखेन पुरुषेण सहानुभूय प्रेमानुविद्वहृदय प्रियभक्तलब्धे रामानुजाङ्कमले रमतां मनो मे श्लोकाष्टकमिदं पुण्यं यो भक्त्या प्रत्यहं पठेत् आकारत्रयसम्पन्नः शोकाब्धिं तरति ध्रुवम् इति श्रीरामानुजाष्टकं समाप्तम्।